संयोगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिर्यो मद्भक्तः स मे। यस्मान्नो विजते लोकाः लोकान्नो विजते हर्षामर्षभयोद्वेगैर्मुक्तो यस्य च मे। अनपेक्षा शुचिर्दक्षा उदासीनो गतवेदः सर्वारम्भपरित्यागी यो मद्भक्तः विशति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमां यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केन अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः। ये।